नमो नमः। सर्वेभ्यः शरन्नवरात्रिपर्वणः हार्दाः शुभाशयाः। अस्य पर्वणः आचरणं सम्प्रति शृङ्गगिरौ महता वैभवेन जायमानमस्ति। अत्र दक्षिणाम्नाय शृङ्गेरी शारदापीठे वयं बहून् कार्यक्रमान् द्रष्टुं शक्नुमः। अत्र नवरात्रिसमये देव्याः शारदाम्बायाः कृते प्रत्येकस्मिन् दिने एकैकः अलङ्कारः भवति। अस्य पर्वणः प्रतिसायङ्काले डोलोत्सव इति एकः विशिष्टः कार्यक्रमः मठे प्रचलति। तत्र श्रीचरणाः आगत्य अस्मिन् सन्दर्भे आरूढाः भवन्ति। भगवती शारदाम्बा डोलायां विराजमाना भवति। अस्मिन् डोलोत्सवे आदौ श्रीचरणानां सन्निधौ वेदमन्त्राः पठ्यन्ते। अनन्तरं सौन्दर्यलहरी इत्यस्य ग्रन्थस्य 10 श्लोकाः पठ्यन्ते। तदनन्तरं सङ्गीतकार्यक्रमाः भवन्ति। रात्रिसमये 9:30 दर्बार् इति नाम्ना महान् उत्सवः जगद्गुरूणाम् उपस्थितौ शारदाम्बायाः सन्निधौ प्रचलति। अत्र जगद्गुरवः महाराज इव अलङ्कृताः भूत्वा पीठारोहणं कुर्वन्ति। तेषां सन्निधौ दुर्गासप्तशतीपारायणं क्रियते। एवञ्च चतुर्णां वेदानां मन्त्राः पठ्यन्ते। अयम् उत्सवः श्रीमठस्य प्राचीना परम्परा वर्तते। इमम् उत्सवं द्रष्टुं बहुभ्यः प्रदेशेभ्यः जनाः आगच्छन्ति। अस्मिन् उत्सवे वयं भागग्रहणं कुर्मः चेत् अस्माकं कृते महान् प्रमोदः जायते। नवरात्रिसन्दर्भे इतोपि विशिष्टाः अंशाः वर्तन्ते। रात्रौ बहुभिः विद्युद्दीपैः देवालयः प्रकाश्यते। तद्द्रष्टुं बहु मनोहरं भवति। अस्मिन् नवरात्रौ नूतनतया एकः महान् विशेषः विद्यते। अत्र बह्व्यः पुत्तलिकाः संस्थाप्यन्ते। एतासु पुत्तलिकासु काचित् विशिष्टा कला विद्यते। एवञ्च भगवताम् आदिशङ्कराचार्याणां जीवनचरित्रं कलारूपेण द्रष्टुं शक्यते। तेषां दिग्विजययात्रा, मण्डनमिश्रेण सह तेषां वादः, एते सर्वे कलारूपेण द्रष्टुं शक्यन्ते। अस्माकं धर्मः संस्कृतिश्च अत्र बहु विशिष्टरूपेण द्रष्टुं शक्येते। इदं बहु विशिष्टं प्रदर्शनं वर्तते। एवमेव शृङ्गगिरौ आकर्षिका मेला आगच्छति। तत्र वीथि उत्सव इति नाम्ना कश्चन उत्सवः प्रचलति। तत्र भगवत्याः शारदाम्बायाः दिव्यमूर्तिः नीयते। नानाविधानां वस्तूनाम् आपणानि अपि भवन्ति। अयं नवरात्रिमहोत्सवः शृङ्गगिरेः कृते बहु तेजोमयः वर्तते। अस्य वैभवं द्रष्टुं द्युलोक एव समागतः इति भाति। सामेव स तु जिह्वाग्रे वीणापुस्तकधारिणी विरिञ्चिवल्लभा देवी सर्वशुक्ला सरस्वती। धन्यवादाः।